नमस्कारः। ई-पाठशालायाम् अस्यां भवतः स्वागतम्। इदानीं भवान् सिद्धान्तशिरोमणेः त्रिप्रश्नाधिकारान्तविषये प्रथमपाठे पठिष्यति। इदानीम् एषः प्रथमपाठः सिद्धान्तशिरोमणेः परिचयः इति विषये विद्यते। अस्मिन् पाठे अस्य अध्ययनेन भवान् सिद्धान्तशिरोमणेः प्रकृतविषयाणां विषये पठिष्यति, तेषां ज्ञानं भविष्यति। अस्य अध्ययनेन ग्रन्थविषये रुचिः भविष्यति। अनेन पाठेन सिद्धान्तशिरोमणेः प्रतिपादितविषयाणां सारल्येन ज्ञानं कर्तुं समर्थो भविष्यति। पाठस्यास्य अध्ययनेन शोधे जिज्ञासा भविष्यति। प्राचीनगणितस्य खगोलस्य वा परिचये भवान् दक्षो भविष्यति। वस्तुतः अस्य आरम्भात् प्राक् किञ्चित् ग्रन्थकर्तुः विषये, भास्करस्य विषये ज्ञानम् आवश्यकमस्ति। भास्करस्य 12 शताब्द्यां विरचिते सिद्धान्तशिरोमणौ 4 अध्यायाः सन्ति। तत्र प्रथमः अध्यायः व्यक्तगणिताख्यः, पाटीगणिताख्यो वा पाटीगणितं, द्वितीयो बीजगणिताख्यो अव्यक्तगणिताख्यः, तृतीयश्च ग्रहगणिताध्यायः, चतुर्थः गोलाध्यायविषये विद्यते। अनेन प्रकारेण सिद्धान्तशिरोमणेः 4 विभागाः कृताः: पाटीगणितं, बीजगणितं, ग्रहगणिताध्यायः, गोलाध्यायश्च। सर्वप्रथमं क्रमशः यदि भवान् पठति तर्हि भास्करस्य अयं ग्रन्थः लीलावती विशेषेण द्रष्टव्यः। प्रत्येकस्यापि ग्रन्थस्य निश्चितरूपेण किञ्चित् वैशिष्ट्यं भवति। तत्र तावत् प्रथमं लीलावतेः वैशिष्ट्यविषये पठामः। भास्करेण प्रथमं तावत् व्यक्तगणितं लीलावतीत्याख्यं रचितम्। यस्मिन् ग्रन्थे अङ्कगणितस्य समावेशनं वर्तते। भास्करेण बहवः प्रश्नाः सोत्तराः ग्रन्थेऽस्मिन् प्रतिपादिताः। यथा आदौ एव सः सरलात् कठिनं प्रति ग्रन्थे प्रवेशं कारयति। उदाहरणरूपेण बाले बालकुरङ्गलोलनयने लीलावती प्रोच्यतां पञ्चत्र्येकमिता दिवाकरगुणा अंका कतिस्युर्यदि रूपस्थानविभागखण्डगुणते कल्यासि कल्याणिनी छिन्नास्तेन गुणेन तेजगुणिता जाताः कतिस्युर्वद। अस्मिन् अध्याये अभिन्नशून्यपरिकर्माष्टकेषु तेन संकलनं, व्यवकलनं, गुणनभजनं, वर्गानयनं, वर्गमूलानयनं, घनानयनं, घनमूलानयनं च इति एते विषयाः उक्ताः। इति अष्टपरिकर्माणि तेन अस्मिन् ग्रन्थे प्रतिपादितानि। तदतिरिक्ताः तत्र व्यक्तविधिः, व्यस्तविधिः, व्यस्तत्रैराशिकं, कुट्टकः, इष्टकर्म, पंचराशिकम्, अंकपाशादयः, वर्गकर्म, सप्तराशिकः, छायाव्यवहारः, संक्रमणगणितं, नवराशिकं, गुणकर्म, त्रैराशिकं, राशिव्यवहारः इति एते विभागाः कृताः। मूलरूपेण गणितस्य विविध विषयाणां प्रतिपादनं सामान्यतः गुणन, भजन, घनमूल, वर्गमूलादिरीत्या लीलावत्यां प्रतिपादितः। तत्र च कौतुकरूपेण बालभाषया च सरलतया च भास्कराचार्येण विषयाः प्रतिपादिताः। तदर्थं लीलावती गणितग्रन्थेषु श्रेष्ठा विशेषं स्थानं च आवहति इति एतेषाम् उक्तानां विषयाणां लीलावती संबद्धानां
अध्ययनेन तेषु अध्यायेषु प्रायशः अंकगणितरीत्या सर्वेपि विषयाः समाविष्टाः सन्ति। भास्कराचार्यस्य द्वितीयः ग्रन्थः बीजगणितम्। बीजगणिते अव्यक्तगणितम् इति विद्यते। अव्यक्तं नाम किं? तर्हि तत्र संख्यानाम् अभावः। अक्षराणाम् आ का आदि योगेन गणितं प्रतिपादितं। तत्र च सः यावत् तावत् कालक नीलक पीतक इत्यादिभिः संज्ञाभिः अव्यक्तगणितं प्रतिपादितवान्। तत्र च वस्तुतः बीजगणितम् अव्यक्तगणितम् इति कथ्यते, अर्थात् येन अकारादि अक्षरादीनां संख्यारूपं व्यक्तमानं प्राप्यते तत् बीजगणितम् अथवा अव्यक्तगणितम् इति कथ्यते। अस्य प्रयोजनावसरे स्वयमेव कथयति भास्कराचार्यः, पूर्वप्रोक्तं व्यक्तमव्यक्तबीजं प्रायः प्रश्नानो विना व्यक्तयुक्त्या ज्ञातुं शक्या मंददीभिर्नितान्तं यस्मात् तस्मात् वच्मि बीजक्रियां च। अर्थात बीजगणितस्य निदानभूतं पाटीगणितं मया भास्कराचार्येण पूर्वलिखितमेव, परं तत्र पाटीगणिते अव्यक्तगणितस्य नियमज्ञानमनन्तरा सर्वे प्रश्नाः न सिद्ध्यन्ति। मंदधियस्तु तज्ज्ञानम् अनन्तरं नितान्तं प्रश्नान् नावगमिष्यन्ति। अतः बीजक्रियां च विशेषरूपेण अहमत्र वच्मि। अतः भास्कराचार्यः बीजगणिते कान् विषयान् लिलेख इति किञ्चित् पश्यामः। तत्रापि सः सरलरीत्या लीलावती सदृशान् एव विषयान् गणितपद्धतीन् अक्षराणां सहयोगेन अव्यक्तरूपेण प्रतिपादितवान्। तेषु धनर्ण षड्विधं, संकलनादिकं, धनर्ण व्यवकलनं, गुणनं, भजनं, शून्य परिकर्म, अव्यक्त षड्विधं, अनेक वर्ण षड्विधं, एक वर्ण मध्यमाहरणं, करणी षड्विधं, कुट्टकः, वर्ग प्रकृतिः, चक्रवालम्, एक वर्ण समीकरणम्, अनेक वर्ण समीकरणम्, अनेक वर्ण मध्यमाहरणम् इति एतान् अव्यक्त संबद्ध विषयान् अत्यंत रोचक रूपेण भास्कराचार्यः बीजगणिते प्रतिपादितवान्। वस्तुतः बीजगणितम् अस्मिन् जगति पाश्चात्य संज्ञाभिः व्यवह्रियते। इदानीम् अलजब्रा इति नाम्ना तस्य व्यवहारः लोके क्रियते, किन्तु तत्रोक्ताः बहवः विषयाः भास्कर संबद्धाः एव इति। अनेन रूपेण लीलावती बीजगणिताख्यौ द्वौ अपि ग्रन्थौ भास्कराचार्यस्य अतीव प्रसिद्धौ, तौ च ग्रन्थौ भारते गणितविद्यापाटवे भास्करस्य वैशिष्ट्यं स्थापयतः। इदानीं सिद्धान्तशिरोमणेः ग्रहगणिताध्यायः। अत्र सिद्धान्तज्यौतिषविषयाणां गणितीयविवेचनमस्ति। भास्करेण स्वपूर्वाचार्याणां ग्रन्थानां स्वमतानुसारं खण्डनं मण्डनं च कृतम्। तत्र च मुख्यतः ब्राह्मस्फुटसिद्धान्तमनुसृत्य स्वकीयसिद्धान्तशिरोमणेः रचना कृता। यथा तैः स्वयमेवोक्तं कृतिर्जयति जिष्णुजो गणकचक्रचूडामणिर्जयति ललितोक्तयः प्रथिततन्त्रसद्युक्तयः वराहमिहिरादयः समवलोक्य येषां कृतीः कृतिर्भवति मादृशोऽप्यतनुतन्त्रबन्धे अल्पधीः। कृतिर्भवति मादृशो अपि तनुतन्त्रबन्धे अल्पधीः इति रूपेण भास्कर रचित
ग्रहगणिताध्यायः सिद्धान्तग्रन्थेषु परमं स्थानं लभते। अयमेव मुख्यतः ज्योतिषशास्त्रे सिद्धान्तस्कन्धे मुख्यं स्थानम् अलङ्करोति। अस्मिन् खण्डे वस्तुतः यथा नाम्ना एव प्रतिभाति गणिताध्यायः, अतः तत्र ग्रहसम्बद्धगणितम् अत्र वर्णितम्। तत्र च मध्यमाधिकारः, स्पष्टाधिकारः, त्रिप्रश्नाधिकारः, ग्रहणसंभवाधिकारः, चन्द्रग्रहणाधिकारः, सूर्यग्रहणाधिकारः, ग्रहच्छायास्ताधिकारः, शृङ्गोन्नत्यधिकारः, ग्रहयुत्यधिकारः, वाताधिकारश्च इति एते विषयाः भास्कराचार्येण अतीव रोचकरूपेण वर्णिताः। वस्तुतः अध्यायानाम् एव संज्ञा अत्र अधिकार इति शब्देन कृता, अतः मध्यमाधिकारे मध्यम अध्यायः इति कथितम्। इत्यादयः एते विषयाः ग्रहगणिताध्याये संक्षिप्त सारगर्भितरूपेण वर्णिताः। इदानीं क्रमशः मध्यमाधिकारविषये किञ्चित् ज्ञानम् आवश्यकम्, तद्विषये वच्मि। मध्यमाधिकारः कः, तत्र केषां विषयाणां वर्णनं भवति, अथवा कीदृशाः विषयाः तत्र आचार्य भास्करेण सिद्धान्तशिरोमणौ वर्णिताः, तेषां विषये किञ्चित् अवधानं ददातु। वस्तुतः मध्यममानेन सम्बद्धः अधिकारोऽयम्, अर्थात् अस्मिन् अध्याये कथं ग्रहाणां मध्यममानं प्रापयेत् इत्यनेन सम्बन्धितश्लोकाः सूत्राणि वा सन्ति अधिकारेऽस्मिन्। अस्य अधिकारस्य षड्विभागाः सन्ति, यथा कालमानाध्यायः, भगणाध्यायः, ग्रहानयनाध्यायः, कक्षाप्रकारेण ग्रह अनयनाध्यायः, प्रत्यब्दशुद्धिः, अधिमासादिनिर्णयः। अत्र कालमानाध्याये विशेषान् कालमानान् भास्कराचार्यः वर्णयति। भगणाध्याये सः ग्रहाणां भगणविषये, सूर्यचन्द्रादीनां भगणस्थितिविषये तेषां मानानि च विशेषरूपेण लिखितवान्। तथैव ग्रहानयनाध्याये ग्रहाणाम् आनयनं स्पष्टीकरणं केन गणितेन वा भवेत् इति सर्वान् विषयान् ग्रहानयनाध्याये भास्कराचार्यः लिखितवान्। कक्षाप्रकारेण ग्रहानयनाध्याये कक्षायाः मानादीनां साधनं कृत्वा तन्माध्यमेन ग्रहानयनं केन प्रकारेण कर्तव्यम् इति तत्र लिखितवान्। पुनश्च अब्दशुद्धिः, प्रत्यब्दशुद्धिश्च कथं करणीयमिति प्रत्यब्दशुद्धौ, अधिमासादिनिर्णयश्च अधिमासनिर्णयादि अध्याये भास्कराचार्यः लिखितवान्। अध्यायेऽस्मिन् मध्यमाधिकारे विशेषरूपेण सः कालमानविषये ज्योतिषशास्त्रविषये च कथयति। ज्योतिषशास्त्रमिदं कालसाधकम् एव। कालस्य साधनं किमर्थं तत्सर्वं सः वदति। वेदास्तावद् यज्ञकर्म प्रवृत्ताः यज्ञाः प्रोक्तास्ते तु कालाश्रयेण शास्त्रादस्मात् कालबोधो यतस्यात् वेदांगत्वं ज्योतिषस्योक्तमस्मात्। भास्कराचार्यस्य इदं वैशिष्ट्यं। सः सिद्धान्तशिरोमणिग्रन्थं वैज्ञानिकपद्धत्या प्रतिपादितवान्, किन्तु कुत्रापि वेदविरुद्धवार्तां नैव उपस्थापितवान्। तस्य वेदरीत्या समाधानं कृतवान्। अतः सः वेदानां स्थितिः यज्ञनिमित्तं, यज्ञानां स्थितिः जगतः प्रभूतये, तेषां यज्ञानां स्थितिः वेदाधीना, वेदाश्च यज्ञाश्च कालाधीनाः इति प्रतिपादयामास। अनेन प्रकारेण ज्योतिषस्य वेदांगत्वं तेन सिद्धीकृतं। तदाधारेण ज्योतिषस्याध्ययनम् अस्माभिः नितराम् आवश्यकम् इति तत्र प्रतिपादयति। पुनश्च
स्पष्टाधिकारः। स्पष्टाधिकारे स्फुटग्रहानयनार्थं प्रतिपादितः अधिकारः स्पष्टाधिकारः। अधिकारस्यास्य प्रयोजनावसरे स्वयमेव कथयति भास्करः विशेषरूपेण यात्रा विवाहोत्सवजातकादौ खेटैः स्फुटैरेव फलस्फुटत्वं स्यात् प्रोच्यते तेन नभश्चराणां स्फुटक्रिया दृग्गणितैककृत्या। अर्थात यात्रा विषयो वा भवतु, विवाहो वा भवतु, अस्माकम् उत्सवाः वा भवन्तु, तेषां सर्वेषां स्पष्टता नितराम् अपेक्षते। तेषां स्पष्टता कदा भवति? यदा ग्रहाणां स्पष्टीकरणं भवति। अतः ग्रहस्य स्पष्टीकरणे सत्येव यात्रा विवाहोत्सवादीनां सम्यक् प्रतिपत्तिर्भवति। अतः ग्रह स्पष्टीकरणं नितराम् अपेक्षते इति सः स्पष्टाधिकारे विवृणोति। अतः यैः संस्कारैः ग्रहाः स्फुटत्वं यान्ति तत्सर्वं कथयामि इति भास्करः प्रतिपादयति। तत्र के विषयाः इत्युक्ते सति अर्धज्यासाधनं, पूर्णज्यासाधनं, चापानयनं, क्रांतिज्यासाधनं, परमक्रांतिज्यासाधनं, भोग्यखण्डस्पष्टीकरणं, मन्दफलानयनं, शीघ्रफलानयनं, परिध्यादीनां साधनं, करणानयनं, नतकर्मसाधनं, अन्ये च एतत् संबद्ध विषयाः एव उदयास्तसंभवं, ग्रहस्पष्टीकरणं, गतिस्पष्टीकरणं, फलभाग्यानं, पंचज्यासाधनं, चरानयनं, लंकोदयसाधनं, भुजान्तरः, उदयांतरानयनं, औदयिकर्म, पंचांगसाधनं च इति एतेषां विशदानां विषयाणां वर्णनं कृतवान् भास्कराचार्यः सिद्धान्तशिरोमणेः स्पष्टाधिकारे। पुनश्च तस्य त्रिप्रश्नाधिकारः। वस्तुतः त्रिप्रश्नाधिकारो नाम किं? यत्र प्रश्नत्रयाणां वर्णनं वर्तते स एव त्रिप्रश्नाधिकारः। तत्र के च ते प्रश्नाः? एतस्य उत्तरमपि भास्कराचार्यः स्वयमेव ददाति। जगुर्विदोदः किल कालतन्त्रं दिग्देशकालावगमोऽत्र यस्मिन् त्रिप्रश्ननाम्नि प्रचुरोक्तिधाम्नि ब्रुवेधिकारं तमशेषसारम्। वस्तुतः दिग्देशकालाख्याः त्रिप्रश्नाः भवन्ति। अर्थात दिक्संबद्ध प्रश्नः, देशसंबद्ध प्रश्नः, कालसंबद्ध प्रश्नश्च इति प्रश्नत्रयमेव प्रश्नाधिकार विषयाः भवन्ति। त्रिप्रश्नाधिकार विषयाः भवन्ति। तत्र दिक्साधनं कथं भवेत्, अक्षांशादीनां ज्ञानं कथं भवेत्, तथा च लग्नादीनां कालादीनां च ज्ञानं कथं भवेत् इत्यादयः विषयाः आचार्यैः बहूनां सूत्राणां मध्ये कथिताः। अस्मिन् अधिकारे 900 सः कानिचन विषयान् कथयामास। ते च विषयाः लग्नानयनं, लग्नात् इष्टकालज्ञानं, विलोमेन लग्नानयनं, छायानयनं, छायातः करणज्ञानं, छायातः रविज्ञानं, मध्यमकरणादीनां ज्ञानं, करणात् छायाज्ञानं, ततश्च एतत् संबद्ध विषयाः अत्यन्तं महत्वपूर्णाः। ते च अक्षक्षेत्राणां प्रतिपादनं, कोणशङ्कोः आनयनं, उन्मण्डलकरणात् मध्यमकरणादीनां ज्ञानं, विविध प्रश्नाः तेषाम् उत्तराणि च क्रमशः आचार्येण अस्मिन् अधिकारे रोचकरूपेण वर्णितानि। अतः त्रिप्रश्नाधिकारोऽयमपि सिद्धान्तशिरोमणेः
विशेषं महत्वम् आवहति। ततः परं पर्वसंभवाधिकारः गृह्यते अनेनेति व्युत्पत्त्या ग्रहण शब्दस्योत्पत्तिर्भवति। अर्थात यदि कोऽपि ग्राहकः ग्राह्यं गृह्णाति तदा ग्रहणं संभवति इति। तदेव ग्रहणं पर्वपदेनाभिहितो भवति। ग्रहणं तु ग्रहाणामन्तराभावत्वे एव संभवति। अतः ग्रहाणाम् अंतराभावत्वं केन प्रकारेण साधयेत् कियन्मिते 15 श्लोकेषु तस्य वर्णनं कृतमस्ति। तदेव पर्वसंभवाधिकारः। अग्रे च ग्रहणविषये विशेषरूपेण वर्णयन् अधिकारद्वयं भास्कराचार्येण लिखितं। तत्रादौ चन्द्रग्रहणाधिकारः। अत्र आचार्येण ग्रहणाधिकारस्य महत्वं प्रयोजनं च प्रदर्शयन् सूर्यचन्द्रकक्षाव्यासकला कर्णयोजनात्मक कर्णयोजनबिम्बयोजन कलाबिम्ब कलाचन्द्र विक्षेपग्रास स्थिति स्फुटीकरणादीनाम् इष्टकलात् भुजज्ञानं ग्रासात् कालज्ञानं वलन परिलेख सम्मीलनादि विषयाणां विवेचनम् 39 श्लोकेषु कृतम्। विशेषेण ग्राह्य ग्राहक संबंध विषये, चंद्रग्रहण संभावना विषये, भूभा चंद्रयोः पारस्परिक संबंध विषये चंद्रग्रहणे अत्यन्तं वैज्ञानिक रीत्या भास्कराचार्येण उल्लेखः कृतः। अग्रे च सूर्यग्रहणाधिकारः। सूर्यग्रहणं सूर्यस्य ग्रहणं सूर्यग्रहणं तत्संबन्ध्यधिकारः सूर्यग्रहणाधिकारः। अर्थात सूर्यग्रहणं कथं भवति, कदा च, कानि च तस्योपकरणानि सन्ति इत्यादीनां विशदविवेचनं वर्तते अधिकारेऽस्मिन्। यथा नतिलम्बयोः आनयनं, प्रयोजनं, परिभाषा च, दृक्षेपसाधनं, दृक्षेपान्नतिज्ञानं, सम्मीलनोन्मीलनस्पर्शमोक्षादीनां ज्ञानम् इत्यादीनां विवेचनम् 19 श्लोकेषु आचार्येण कृतम्। ग्रहणे सूर्यग्रहण विषये विशेषेण ग्राह्यग्राहक संबंध विषये, भूभा चंद्र सूर्य त्रयाणां संबंध विषये, ग्रहस्य पंचानाम् अवस्थानां विषये अत्यन्तं वैज्ञानिकतया भास्कराचार्यः प्रतिपादितवान्। चंद्रग्रहणे सूर्यग्रहणे च ग्रहणारंभः कस्मात् भागात् कस्यां दिशि, मध्यमग्रहणं कदा, मोक्षश्च कदा, एतेषां विषयेष्वपि सिद्धान्तशिरोमणौ ग्रहणाधिकारे भास्कराचार्यः लिलेख। अग्रे च ग्रहच्छायाधिकारः। वस्तुतः स्पष्टाधिकार संबंधस्य अयम् अधिकारः। अर्थात स्पष्टाधिकारे ग्रहाः दृक्तुल्यतां यान्ति, न तु दृक्सिद्धाः भवन्ति। अतः ते दृक्सिद्धाः कथं भवेयुः इत्यस्मिन् प्रसंगे आचार्यैः अधिकारेऽस्मिन् वर्णितम्। अयमपि अधिकारः अत्यन्तं वैज्ञानिकः रोचकश्च। पुनश्च उदयास्ताधिकारः। अधिकारस्यास्य संबंधः ग्रहाणाम् उदयास्तेन सह वर्तते। ग्रहाः क्षितिजाधो गतत्वात् न दृश्यन्ते वा सूर्यकिरणैः अभिभूतत्वात्। अतः ग्रहाणाम् उदयास्तः कथं भवति, कथं साधयेत् इत्यस्मिन् प्रसंगे आचार्यैः वर्णितं। नित्योदयास्तयोः गतगम्यलक्षणानि वर्णितानि, तदंतर घटिकाज्ञानं, कालांशानयनम् इत्यादयः इति एतेषु विषयेषु 16 श्लोकेषु वर्णनं कृतम्। तत्रैव अन्येपि विषयाः ग्रह उदयास्त सम्बद्धाः सरलतया वर्णिताः। अग्रिमः शृंगोन्नत्यधिकारः। भारतीय ज्ञान विज्ञान परंपरायां चंद्रशृंगोन्नतिमारभ्य समर्घता महर्घतादीनां विचारः क्रियते। अतः आचार्यैः अधिकारेऽस्मिन्
द्वादश श्लोकेषु चंद्रस्य शुक्लांगुल साधनम, शंकुतलानयनम, भुजज्ञानम, दिग्बलादीनां विवेचनं कृतम्। अग्रिमः ग्रहयुत्यधिकारः। अत्र ग्रहाणां मध्यबिंब स्पष्टीकरण, युतिकाल ज्ञान, दक्षिणोत्तर ज्ञान, भेदयोग लंबनादीनां विषयाणां वर्णनं नवश्लोकेषु आचार्येण कृतम्। ततः भग्रहयुत्यधिकारः। अत्र 21 श्लोकेषु नक्षत्राणां ध्रुवक शरोदयास्तयुति अगस्त्य लुब्धकादीनां विस्तृतं वर्णनं कृतम्। पुनः पाताधिकारः। अत्र चंद्र विशेषता, व्यतिपात, वैधृति, क्रांतिपात स्थित्योः अर्धं पात प्रयोजनादीनां विस्तृतं विवेचनं 21 श्लोकेषु भास्कराचार्येण कृतम्। ततः गोलाध्यायः। गोलाध्यायः भास्कराचार्यस्य विशिष्टः। अस्मिन् अध्याये गणिताध्याये समागतानां विषयाणाम् उपपत्त्यात्मकं विवेचनम् आचार्येण स्वपूर्वाचार्याणां मतमनुसृत्य कृतम्। पूर्वाचार्येषु ब्रह्मगुप्त लल्लाद्याचार्याणां ग्रन्थेषु एतादृशानां वर्णनं दृष्टिगोचरं भवति। अत्र गोलप्रशंसा, गोलस्वरूप, प्रश्नाध्याय, भुवनकोश, मध्यगतिवासना, छेद्यकाधिकार, गोलबंधाधिकार, त्रिप्रश्नवासना, ग्रहणवासना, उदयास्तवासना, श्रृंगोन्नतिवासना, यंत्राध्याय, ऋतुवर्णनाध्याय, प्रश्नाध्याय, ज्योत्पत्त्यादि 14 प्रकरणेषु केवलं मृतुवर्णनं प्रकरणं विहाय सर्वेषु प्रकरणेषु गणितीय व्युत्पत्त्यात्मकं विवेचनमेव दृश्यते। कतिपयस्थलेषु पूर्वाचार्याणां खण्डनं मण्डनं कृत्वा सम्यक् युक्तियुक्तं समीचीनं मतम् आचार्येण अत्र उद्धृतम्। इत्थं विवेचनं च विद्यते। गोलप्रशंसा। गोलप्रशंसा विषये आचार्येण मंगलाचरणे भारती गणेशयोः वन्दनं कृत्वा नवश्लोकेषु गोलग्रन्थ कारण, गोलप्रशंसा, गोलान् अभिगणक उपहास, गोलस्वरूप, गणित प्रशंसा, ज्योतिष शास्त्रश्रवणाधिकारी लक्षण, व्याकरण विषयान् एतेषां समेषां विवेचनं प्रदर्शनं च स्वग्रन्थस्य सिद्धान्त शिरोमणेः प्रशंसा कृता। तद्यथा सः कथयति, गोलं श्रोतुं यदि तव मतिर् भास्करीयं शृणुत्वं, नो संक्षिप्तो न च बहुवृथा विस्तरः शास्त्रतत्त्वं, लीलागम्यः सुललितपदः प्रश्नरम्यः स यस्माद् विद्वन् विद्वत् सदसि पठतां पंडितोक्तिं व्यनक्ति। गोलस्वरूप प्रश्नाध्यायः। अत्र 10 श्लोकेषु गोलस्वरूप प्रश्नानां वर्णनं दृश्यते। तत्र भूगोल ग्रह स्पष्टीकरण, देशांतर, उदयांतर, भुजांतर, उच्चनीच, पात, महापाताकर्षण, मंदफल, शीघ्रफल, उदयास्त, अहर्निश, दिग्ज्या, क्रांतिज्या, समशंक्वाक्षांश ग्रहण श्रृंगोन्नत्यादीनां संबंधितानां विषयाणां प्रश्नाः सन्ति। भुवनकोशाध्यायः। अत्र सर्वप्रथमं सृष्टिप्रक्रियायाः वर्णनं दृश्यते। तदनन्तरं भूमेरुपरिक्रमेण चंद्र, बुध, शुक्र, रवि, भौम, गुरु, शनि नक्षत्राणां कक्षाणां वर्णनं विद्यते। एतेषां सर्वेषां पिण्डानाम् आधारः कोऽपि वस्तु नास्ति, केवलं तेषां स्वशक्तिरेव एतेषाम् आधारो विद्यते। अस्य भूमेः पृष्ठभागोपरि सर्वत्र मानव देव दैत्यादयः सदैव तिष्ठन्ति। यथा कदम्ब पुष्पग्रन्थिं परितः केसर प्रसरोऽस्ति, तथैव भूमिं परितः सर्वत्रापि पर्वत, उद्यान, ग्रामादयः सन्ति।
पृथिव्या आधारोपि आचार्यः खण्डनम् अकरोत्। अस्य मतस्य खण्डनं कुर्वन्नाचार्यः कथयति यत् यदि भूमेराधारः स्यात् तर्हि तस्य आधारः परम्परया कोऽस्ति इत्यादयः अनेकाः प्रश्नाः उत्पद्यन्ते। अनेन प्रकारेण उत्तरोत्तरम् आधारकल्पनया अनवस्था दोषो भविष्यति। यदि अन्ते स्वशक्तेः कल्पना भविष्यति तर्हि पूर्वमेव कथं न तस्य स्वशक्तेः कल्पना अस्माभिः कर्तव्या। अतः इदमेव तथ्यं यद् भूमिः स्वशक्त्यैव व्योम्नि तिष्ठति। यथोक्तं तेन स्वकीये ग्रन्थे आकृष्टिशक्तिश्च महीतया यत् खस्थं गुरुं स्वाभिमुखं स्वशक्त्या आकृष्यते तत् पततीव भाति समे समन्तात् क्व पतत्वियं खे। अत्र विशेषेण द्रष्टव्यं यत् बौद्धमतानुसारं भूमेः निरन्तरपतनस्य जैनानां द्वौ सूर्यौ द्वौ चन्द्रौ भवतौ अस्य मेरोः पृष्ठे भागे सूर्यस्य गमनात् रात्रिः तथा च भूमेः समतायाः खण्डनमाचार्येण दृढतापूर्वकं कृतम्। अनन्तरं पुराणोक्तं भौगोलिकं वर्णनमपि उद्धृतमस्ति। तथा च लोकव्यवस्था, दिनव्यवस्था, वचक्रभ्रमणव्यवस्था, ध्रुवनक्षत्रस्थितिः, ध्रुवोन्नतांश, भूपरिधि, व्यास, पृष्ठफल, प्रलय ब्रह्माण्डादीनां विषयाणां विवेचनं दृश्यते। अत्र आचार्यस्य परिधिव्यासानुपातः 3.14 समीचीनं। तथा च आचार्यैः लल्लाचार्यस्य भूपृष्ठफलस्य खण्डनं कृत्वा स्वकीयं मतं स्थापितम्। एतादृशानां बहूनां विषयाणां विवेचनं 69 श्लोकेषु विद्यते। अग्रे मध्यगतिवासना। अस्मिन् अध्याये ग्रहाणां मध्यमा गतिः, प्रथमत्रे श्लोकेषु भूमेरुपरि सप्तवायूनां वर्णनं, प्रवहवायोर्वशात् ग्रहाणां पूर्वाभिमुखगीतिर्भवति। एतस्यानन्तरं वर्षमध्ये सावनदिनसंख्या, चान्द्रमासादिमास, अवम उदयांतर कर्म, देशांतर, पूर्वापरस्पष्ट भूपरिधि स्वरूपादीनां विषयाणां विस्तृतम् उपपत्त्यात्मकं विवेचनं वर्तते। अत्र 25 श्लोकाः सन्ति। अग्रे छेद्यकाधिकारः। अस्मिन् प्रकरणे छेद्यकाधिकारे भास्कराचार्यः सूर्यादीनां पिण्डानां स्थानं गोलस्थितिश्च वर्णितम्। सर्वप्रथमं ज्योत्पत्तेः वर्णनं, तदनन्तरं फलानयन कर्णानयन नीचोच्चवृत्तभंगी नतकर्म गतिफलाभाव भुजान्तरादीनां विषयाणाम् उपपत्त्यात्मकं विवेचनं विद्यते। अर्थात् मुख्यतोऽत्र मध्यमग्रहाणां स्पष्टीकरणार्थे ग्रहगोलीयान् अनेकयुक्तीनां व्याख्यानम् उपपत्त्यात्मकं च ज्ञानं यत्र भवति सोऽस्ति छेद्यकः। अत्रैव आचार्येण कथितं यत् पृथ्वी ब्रह्माण्डस्य केन्द्रे तु अस्ति, परन्तु ग्रहाणां कक्षायाः केन्द्रे भूकेन्द्रं नास्ति। पृथिव्येतर कोऽपि बिन्दुः भवितुं शक्नोति। उक्तविवेचने 44 श्लोकेषु सर्वं वृत्तान्तं प्राप्यते। गोलबन्धाधिकारः। अत्र अत्यन्तं सरल वंशशलाकावलयैः भूगोलखगोलयोः विषुवत्पूर्वापरयाम्योत्तरक्रान्तिकोणोन्मण्डलादिभ्यः वृत्तेभ्यः खगोलमण्डले भूगोलस्य स्वरूपनिर्माणस्य विवेचनमाचार्येण विहितम्। तथा चायनांशक्रान्तिशरादयः कतिपयोपयोगादीनां वस्तूनां परिणामज्ञानम् अत्र तत्सम्बद्धाः नियमाश्च सन्ति। अस्मिन् अध्याये 31 श्लोकाः सन्ति। अनन्तरं त्रिप्रश्नवासना। भास्कराचार्यः अस्मिन् अध्याये 49 श्लोकेषु मुख्यतः दिग् देश काल विषयाणां विवेचनं कृतवान्। यथा चर सूर्योदयास्त दिनमान लंकोदय स्वोदयादि दिन निशोः लघुत्व महत्व हेतुः मेरु संस्थानं चंद्रस्य दिनरात्रि व्यवस्था ब्राह्म दिवसोपपत्तिः राश्युदयं लग्नम अक्षांशाः लंबांशाः शंकुः क्रांतिक्षेत्रम् अक्षक्षेत्रादीनां विषयाणाम् उपपत्त्यात्मकं विवेचनं कृतवान्। पुनः ग्रहणवासना। अस्मिन् अध्याये 74 श्लोकेषु चन्द्रार्कग्रहणयोः स्पर्शमोक्षयोः दिग्व्यवस्था
छादकनिर्णयं नतिलम्बनयोः कारणम् अनयोः उपपत्त्यात्मकं विवेचनं वलनवासना लल्लाचार्यस्य त्रुटिः प्रदर्शयन् एतेषां मतानां खण्डनं तथा चोक्तविषयाणां विवेचनम् आचार्येण कृतम्। अनन्तरम् उदयास्तवासना। अस्मिन् अध्याये ग्रहाणाम् उदयास्तसम्बन्धविचारो दृश्यते। ग्रहाणां नित्योदयास्तौ कालांशवशाद् उदयास्तौ बुधशुक्रौ वक्रादिज्ञानं ग्रहाणां कालांशज्ञानं दृक्कर्मशरयोः ज्ञानं विस्तृतरूपेण अत्र दृश्यते। 24 श्लोकैः अत्र विवेचनमस्ति। अनन्तरं शृङ्गोन्नतिवासना। अत्र 6 श्लोकेषु सूक्ष्मरूपेणाचार्येण चन्द्रशुक्लाङ्गुलस्य हेतुत्वं प्रतिपादयन् उक्तं यत् तरणिकिरणसङ्गादेशपीयूषपिण्डो दिनकरदिशि चन्द्रश्चन्द्रिकाभिश्चकास्ति तदितर दिशि बाला कुन्तलश्यामल श्रीर्घटैवनजमूर्ति छायैवातपस्थः। अग्रे यन्त्राध्यायः। अस्मिन् अध्याये 58 श्लोकेषु गोल नाडीवलय यष्टि शङ्कु घटी चक्र चाप तुर्य फलक धीः इति एतेषां यन्त्राणां निर्माणप्रयोगयोः वर्णनं विस्तृतरूपेण प्राप्यते। मूर्तामूर्तकालः ज्ञानं विना यन्त्रैः किमपि नैव भवितुं शक्नोति। यथोक्तं भास्करेण तस्य पंक्तौ दिनगतकालावयवा ज्ञातुमशक्या यतो विना यन्त्रैः वक्ष्ये यन्त्राणि ततः स्फुटानि संक्षेपतः क्वचित्। इदानीं ऋतुवर्णनम्। अत्र वसन्तस्य वर्णनावसरे यथा भास्करः उत्फुल्लन्नवमल्लिका परिमलभ्रानद्भ्रमद्भ्रामरे रेपन्थाः कथमत्यथानि भवतां चेतांसि चैत्रोत्सवे मन्दान्दोलितचूतनूतन घनस्फारस्फुरत्पल्लवैः रुद्वल्लन्नववल्लरी श्वितलपन्त्युच्चैः कलङ्कोकिला। इदानीं प्रश्नाध्यायः। अस्मिन् अध्याये 64 श्लोकेषु प्रश्नानां सोदाहरणं वर्णनं विस्तृतरूपेण दत्तम्। ज्योत्पत्तिः। अस्मिन् अध्याये कोणानां जीवाचापयोगानां ज्याकोटिज्यादीनां वर्णनं कृतम्। भास्कराचार्यः स्वकीये सिद्धान्तशिरोमणि ग्रन्थे विशेषरूपेण किं किं लिखितवान् एतत् सर्वम् इदानीम् अत्र भवान् पठितवान्। तस्य सारांशरूपेण एकवारं पुनः स्मारणं कारयामि। भास्करेण 12 शताब्द्यां विरचिते सिद्धान्तशिरोमणि नामके ग्रन्थे 4 अध्यायाः कृताः। तत्र प्रथमाध्यायः व्यक्तगणिताख्यः, पाटीगणिताख्यः पाटीगणितं वा, द्वितीयो बीजगणिताख्यायः अव्यक्तगणिताख्या, तृतीयः ग्रहगणिताख्यायः, चतुर्थश्च गोलाध्यायः इति। लीलावत्यां भिन्न शून्य परिकर्माष्टादीनां सम्यक्तया वदामश्चेत् तत्र अंकगणितस्य विविध विधीनां वर्णनं कृतं। बीजगणिते अव्यक्तविधीनां लीलावतीरीत्या वर्णनं कृतं। गणिताध्याये 12 अध्यायेषु ग्रहगणितसम्बद्धान् विषयान् वर्णितम्। अग्रे च गोलाध्याये गोलसम्बद्धप्रश्नानां गोलस्वरूपस्य भुवनकोशादीनां च वर्णनं भास्कराचार्येण सम्यक्तया कृतं प्रतिपादितम् इति भवान् सम्यक्तया ज्ञातवान् इति आशयः। शुभं मङ्गलम्।